शिवाय नमो नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं महा ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्ताश्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रुद्रा नवो रूपाः पार्जन्याः भगवते श्रीशां सदाशिवाय नमो नमः। शर्करस्नानं मा ॐ अपाघुं रसमुद्वयस घुं सूर्ये सन्तघुं समाहितं मा अपाघुं रससजो रसस्तम्भो गृणामुपाय गृहीतो सिन्द्राय त्वा जुष्टं गृणामेकतेजो निरिन्द्राय त्वा जुष्टातमं मः भगवते श्रीशां सदाशिवाय नमो नमः। श्रीमृत्युञ्जयाय नमः। पार्थेश्वराय नमो नमः। शर्करस्नानान्ते शुद्धोदकस्नानं मा गङ्गेश्चामनेशेवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरोः। शुद्धस्नानं समर्पयामि। मृतपञ्चामृतस्नानं महा ॐ ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सगदिश्च मे सपीतिश्च मे कृकिश्च मे वृश्च मे जैत्रञ्च म औद्विधिहञ्च मे जग्नेन कल्पन्तां मः। मृतपञ्चामृतस्नानं समर्पयामि। मृतपञ्चामृतस्नानान्ते शुद्धोदकस्नानं महा शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनः श्वेतः श्वेताक्षो ऋणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रुद्रा नवो रूपाः पार्जन्याः शुद्धोदकस्नानं समर्पयामि। ॐ गन्धर्वस्त्वा विश्वावसुः परिदधातु विश्वस्य रिष्टये यजमानस्य परिधिरस्यग्निरीडा ईडिताः। ॐ अघुं सुनाते अघुंसोः पृच्छतां परुखा परुः गन्धस्ते सोममवतु मदाय रसो अच्युताः भगवते श्रीशां सदाशिवाय नमो नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि। शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रुद्रा नवो रूपाः पार्जन्याः भगवते श्रीशां सदाशिवाय नमो नमः। श्रीमृत्युञ्जयाय नमो नमः। श्रीपार्थेश्वराय नमो नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्रायुखं जमदग्नेः कश्यपस्य त्रायुखं वा जदेवे कुत्रायुखं तन्नो अस्तु त्रायुखं महा भगवते श्रीशां सदाशिवाय नमो नमः।